स्वाध्यायः परमं तपः। नमो नमः। भाषाप्रवेशपुस्तकस्य द्वितीयभागस्य त्रयोदशे पाठे अहं डॉक्टर मिहिर उपाध्यायः भवतां हार्दं स्वागतं करोमि। प्रियछात्राः, अद्य वयं त्रयोदशं पाठं भ्रातृमेलनम् इति पठिष्यामः। एतस्मिन् पाठे आत्मनेपदीनां धातूनां लट्लकारस्य अर्थात् वर्तमानकालस्य परिचयः दत्तः अस्ति। मित्राणि, अत्र भवन्तः आत्मनेपदीनां धातूनां परिचयं प्राप्तवन्तः। अत्र आत्मनेपदीधातूनां लट्लकारस्य रूपाणि अस्माभिः पठितानि। आगच्छन्तु वयम् एकं पाठं पठामः। पाठस्य नाम अस्ति भ्रातृमेलनम्। एतस्मिन् पाठे आत्मनेपदीनां धातूनां लट्लकारस्य रूपाणि प्रयुक्तानि सन्ति। आगच्छन्तु वयं पाठं पठित्वा अध्ययनं कुर्मः। एतां कथाम् उच्चैः पठत अवगच्छत च। पाण्डवाः वनवासम् आचरन्तः बद्रिकाश्रमम् आगताः। द्रौपद्याः सहिताः ते तत्र रमणीयेषु काननप्रदेशेषु विहरन्तः रमन्ते। पश्यन्तु, रमते, रमेते, रमन्ते बहुवचनस्य रूपम् अस्ति। रमन्ते नाम आनन्दं कुर्वन्ति इति अर्थः। द्रौपदी अपि विहरन्ति मोदते। एकदा द्रौपदी वायुना आनीतम् एकं सुन्दरं पुष्पम् ईक्षते। पश्यन्तु, ईक्षते अन्यपुरुष एकवचनस्य रूपम्। ईक्षते। तत् सौगन्धिकं कमलम् इति सा जानीते। सा तादृशानि अधिकानि पुष्पाणि कामयते। कामयते नाम इच्छां करोति इति अर्थः। अतः सा पतिं भीमसेनं प्रार्थयते, भवान् एतादृशानि अन्यानि बहूनि पुष्पाणि आनयतु इति। भीमसेनः गदापाणिः सन् प्रतिष्ठते। प्रस्थानं करोति इति अर्थः। ताम् एव दिशं गत्वा सः गन्धमादनपर्वते सर्वत्र मृगयते। सर्वे प्राणिनः तं कुतूहलेन निरीक्षन्ते। निरीक्षन्ते, पश्यन्ति इति अर्थः। निरीक्षणं कुर्वन्ति इति अर्थः। अग्रे गतः भीमसेनः कदलीवनम् आलोकते। आलोकते, पश्यति इति अर्थः। तत्र हनुमान् निद्रावशगः आसीत्। सः स्वर्गद्वारम् आवृत्य शेते स्म। शयनं करोति स्म इति अर्थः। भीमसेनः तस्य समीपं गत्वा सिंहनादं कुरुते। तदा हनुमान् लोचने ईषद् उन्मील्य स्मयते। हसति, स्मयते, हसति इति अर्थः। ततः भाषते च, किमर्थं सुखसुप्तं मां प्रबोधयसि? त्वं कः? किमर्थम् आगतः? एषः देवलोकस्य मार्गः वर्तते। अत्र मनुष्याणां प्रवेशाय अनुमतिः न विद्यते,
इति। तदा भीमसेनः ब्रूते, अहं कुन्तीपुत्रः भीमसेनः, एतेन मार्गेण गन्तुमिच्छामि, त्वमुत्तिष्ठ, मार्गं प्रयच्छ इति। हनुमान् वदति, अहं व्याधिपीडितः अस्मि, अतः उत्थातुं मम शक्तिः न विद्यते। यदि त्वया अवश्यं गन्तव्यं तर्हि मां लङ्घयित्वा गच्छ इति। तदा भीमसेनः वदति, परमात्मा देहं व्याप्य अवतिष्ठते इति अहं जाने। तव लङ्घनेन तस्य अवमाननं कर्तुं न उत्सहे, अन्यथा हनुमान् सागरम् इव त्वां लङ्घयित्वा गच्छेयम् इति। हनुमान् पृच्छति, कः सः हनुमान्? किमर्थं सः सागरं लङ्घितवान् इति। हनुमान् मम भ्राता, रामायणे सः अतिविख्यातः। रामपत्न्याः सीतायाः अन्वेषणाय सः शतयोजनविस्तृतं सागरं लङ्घितवान्। अहमपि बले पराक्रमे युद्धे च तेन तुल्यः वर्ते इति साभिमानं वदति भीमसेनः। अन्ते मार्गं प्रयच्छ इति पुनरपि वदति। हनुमान् वदति, जरया मम उत्थातुं शक्तिः नास्ति, त्वमेव अनुकम्पया एतत् पुच्छम् अपसार्य गच्छ इति। भीमसेनः पुच्छे गृहीत्वा एतं वानरं यमसदनं प्रेषयामि इति मनसा चिन्तयति। ततः सः अवज्ञया वामहस्तेन पुच्छं गृहीतवान्, किन्तु तत् पृच्छं किञ्चिदपि न कम्पते। अधुना भीमसेनः बाहुभ्यां पुच्छम् उत्क्षेप्तुं प्रयतते, तथापि पुच्छं न कम्पते। भीमसेनस्य शरीरं स्विद्यते, प्रस्वेदः भवति, स्विद्यते इति अर्थः। पुनः पुनः प्रयत्नेनापि सः विफलः जायते। सः नितरां लज्जते। अन्ते सः हनुमन्तं नमस्कृत्य प्रार्थयते, कपिशार्दूल, मां क्षम्यताम्। वानररूपदृक् भवान् सिद्धः देवगन्धर्वः वा कः इति वदतु। अहं शिष्यवत् भवन्तं पृच्छामि, कृपया वदतु इति। तदा हनुमान् स्वस्य परिचयम् उक्तवान्। भीमसेनः भक्त्या तं नमस्कृतवान्। हनुमान् प्रीत्या तम् आलिङ्गितवान्। ततः सः भीमसेनस्य प्रार्थनाम् अङ्गीकृत्य रामावतारे स्वस्य यादृशं शरीरम् आसीत् तादृशं विशालं शरीरं दर्शितवान्। अन्ते तम् आशीर्भिः अनुगृह्य अन्तर्हितः अभवत्। अस्मिन् पाठे स्थूलाक्षरैः मुद्रितानि पदानि अत्र लिखत। रमन्ते, मोदते, ईक्षते, जानीते, कामयते, प्रार्थयते, प्रतिष्ठते, मृगयते, निरीक्षन्ते,
आलोकते, शेते, कुरुते, स्मयते, भाषते, वर्तते, ब्रूते, विद्यते, अवतिष्ठते, जाने, उत्सहे, वर्ते, कंपते, जायते, लज्जते, प्रयतते, स्विद्यते। एतानि सर्वाणि आत्मनेपदी क्रियापदानि सन्ति। भवन्तः पुस्तके पश्यन्तु, भवतां पुरतः अपि एतानि उदाहरणानि सन्ति। एतानि वाक्यानि उच्चैः सावधानतया पठत। भक्तः देवं वन्दते, कपोतः आकाशे डयते, वृक्षशाखा वायुना कंपते, धीरः कष्टं सहते, शिशुः क्रमशः वर्धते। मित्राणि, अत्र अहं स्पष्टतां कर्तुम् इच्छामि। वन्दते, अत्र वन्द आत्मनेपदिनः धातु, डयते क्रियापदम् आत्मनेपदिनः क्रियापदम् अन्यपुरुषे एकवचने, कंपते, सहते, वर्धते। अत्र सर्वत्र आत्मनेपदिनः लट्लकारस्य रूपाणि सन्ति। अन्यानि वाक्यानि अपि वयं पश्यामः। ग्रीष्मकाले तापः एधते, छात्रः क्रीडया मोदते, बालः इन्द्रजालं वीक्षते, वीक्षते पश्यति इति अर्थः। गोविन्दः सर्वत्र स्पर्धते, कॉम्पिटिशन स्पर्धां करोति इति अर्थः। अद्य अतीव शैत्यं वर्तते, भवत्यः किमर्थं लज्जन्ते, बहुवचन रूपमस्ति। पश्यन्तु भवन्तः, लज्जते, लज्जेते, लज्जन्ते, अनेन प्रकारेण रूपाणि भवन्ति। अग्रे पश्यामः। ते उच्चैः भाषन्ते, गुरवः छात्रान् क्षमन्ते, दुष्टाः सर्वान् बाधन्ते, मनसि संशयाः जायन्ते, शत्रवः युद्धे म्रियन्ते, जनाः चलनचित्रम् आलोकन्ते, पश्यन्ति इति अर्थः, आलोकन्ते। वैज्ञानिकाः सफलतां प्राप्तुं यतन्ते, यत्नं कुर्वन्ति, प्रयत्नं कुर्वन्ति इति अर्थः, यतन्ते, यतते, यतेते, यतन्ते, अनेन प्रकारेण रूपाणि भविष्यन्ति। अग्रे, एते सर्वदा त्वरन्ते, त्वरां कुर्वन्ति, शीघ्रतां कुर्वन्ति इति अर्थः। एते सर्वदा त्वरन्ते। छात्राः गुरुन् सेवन्ते, सेवां कुर्वन्ति इति अर्थः। अत्र भवद्भिः रूपाणि दृष्टानि। पूर्वम् अस्माभिः पठितानि क्रियापदानि एतादृशानि: गच्छति, पठति, लिखति, तिष्ठति, पश्यति इत्यादीनि। अहम् अग्रे स्पष्टतां कृतवान्। एतानि रूपाणि परस्मैपदिनः। एतेषु वाक्येषु तु सन्ति वन्दते, डयते, कंपते, सहते, वर्धते, एधते इत्येतादृशानि। तर्हि अत्र कः भेदः? वयं पूर्वमेव दृष्टवन्तः, तथापि भवन्तः एकवारं पुनः पश्यन्तु।
यथा एतानि परिशीलयत। अत्र पतति, क्रीडति, नृत्यति, चिन्तयति, स्मरति, गायति, नयति एतानि परस्मैपदीरूपाणि। इदानीं स्पर्धते, वीक्षते, वर्तते, लज्जते, भाषते, यतते, जायते एतानि आत्मनेपदीरूपाणि। वयम् आत्मनेपदीनां प्रयोगं पठितवन्तः। एतानि सर्वाणि रूपाणि लट्लकारस्य नाम वर्तमानकालस्य प्रथमपुरुषैकवचनरूपाणि सन्ति। अत्र केचन अवधातव्याः विषयाः। क्रियापदस्य मूलं धातुः। यथा पठति इत्यस्य क्रियापदस्य मूलं पठ इति धातुः। धातवः त्रिविधाः सन्ति। परस्मैपदिनः धातवः, आत्मनेपदिनः, उभयपदिनः च इति। यथा आदौ मया स्पष्टता कृता। पठ, लिख, क्रीड, मिल, गम इत्यादयः धातवः परस्मैपदिनः धातवः। वयं प्रथमे पुस्तके प्रथमे भागे एतेषाम् अध्ययनं कृतवन्तः। यथा यदि अहं गमधातोः प्रयोगं करोमि तर्हि गच्छति, गच्छतः, गच्छन्ति, गच्छसि, गच्छथः, गच्छथ, गच्छामि, गच्छावः, गच्छामः अनेन प्रकारेण रूपाणि भवन्ति। किन्तु अत्र वन्द, एध, लभ, इक्ष, लज्ज इत्यादयः धातवः आत्मनेपदिनः। परस्मैपदीनां धातूनां लट्लकारस्य प्रथमपुरुषैकवचनरूपेषु अन्ते ति इति श्रूयते। यथा पठति, लिखति, मिलति मया तत्र दर्शितमस्ति। आत्मनेपदीनां धातूनां लट्लकारस्य प्रथमपुरुषैकवचनरूपेषु अन्ते ते इति श्रूयते। यथा वीक्षते, लज्जते, कंपते। अत्र अहं पुनः स्पष्टतां कर्तुम् इच्छामि। वयं तु अन्यपुरुषस्य एकवचनं, द्विवचनं, बहुवचनं, मध्यमपुरुषे अपि एकवचनं, द्विवचनं, बहुवचनं, उत्तमपुरुषे अपि एकवचनं, द्विवचनं, बहुवचनं पठितवन्तः। यथा वीक्षते, वीक्ष धातोः यदि अहं रूपाणि पाठयामि तर्हि वीक्षते, वीक्षेते, वीक्षन्ते, वीक्षसे, वीक्षेथे, वीक्षद्वे, वीक्षे, वीक्षावहे, वीक्षामहे अनेन प्रकारेण रूपाणि भवन्ति। उभयपदीनां तु धातूनां लट्लकारस्य प्रथमपुरुषैकवचनरूपेषु अन्ते ति, ते इत्येतद् उभयमपि श्रूयते। यथा कृ धातु उभयपदी अस्ति तर्हि करोति, कुरुते उभयमपि शुद्धं। याचति, याचते उभयमपि शुद्धं। यदि ज्ञाधातु अस्ति तर्हि जानाति, जानीते एतदपि भवति। मित्राणि, अत्र अहम् एकं विशेषं वक्तुम् इच्छामि। यदि धातु परस्मैपदिनः अस्ति तर्हि तत्र रूपाणि परस्मैपदिधातुनः एव भवन्ति। नाम यदि पठधातु अस्ति तर्हि पठति, पठतः, पठन्ति अनेन प्रकारेण रूपाणि भवन्ति। तत्र पठते, पठेते, पठन्ते अनेन प्रकारेण यदि भवन्तः कुर्वन्ति तर्हि तु रूपम् अशुद्धम्। तद्वद् यदि धातु आत्मनेपदिनः अस्ति, यथा वन्द धातु, तर्हि यदि वन्दति, वन्दतः, वन्दन्ति अनेन प्रकारेण रूपाणि भवन्ति तर्हि तानि रूपाणि अशुद्धानि। कारणं वन्दधातु आत्मनेपदिनः। अतः वन्दते, वन्देते, वन्दन्ते, वन्दसे,
वन्देथे, वन्दद्वे, वन्दे, वन्दावहे, वन्दामहे अनेन प्रकारेण रूपाणि भवन्ति। अत्र अधः कानिचित् क्रियापदरूपाणि सन्ति। सर्वाणि लटलकारस्य प्रथमपुरुषैकवचनरूपाणि पूर्वोक्तायाः सूचनायाः सहायेन एतेषु परस्मैपदीधातूनां रूपाणि आत्मनेपदीधातूनां रूपाणि च पृथक्कृत्य लिखत। अत्र स्वाध्यायः प्रदत्तः अस्ति, भवन्तः स्वयं स्वाध्यायं कुर्वन्तु। अधः कानिचित् क्रियापदरूपाणि सन्ति। सर्वाणि लटलकारस्य प्रथमपुरुषैकवचनरूपाणि पूर्वोक्तायाः सूचनायाः सहायेन एतेषु परस्मैपदीधातूनां रूपाणि आत्मनेपदीधातूनां रूपाणि च पृथक्कृत्य लिखत। यथा पश्यति, पश्यति इति परस्मैपदरूपम्। गूहते, गूहते आत्मनेपदरूपं शोभनम्। द्योतते आत्मनेपदरूपम्। रटति परस्मैपदरूपम्। मोदते शोभनम्। मोदते इति आत्मनेपदरूपम्। अस्ति परस्मैपदरूपम्। पतति परस्मैपदरूपम्। म्रियते समीचीनम्। म्रियते इति आत्मनेपदरूपम्। म्रियते मरणं प्राप्नोति इति अर्थः। गाहते शोभनं। गाहते आत्मनेपदरूपम्। विद्यते, विद्यते अर्थात् अस्ति इति अर्थः। विद्यते आत्मनेपदरूपम्। भाषते शोभनं। भाषते इति आत्मनेपदरूपम्। भाषते अर्थात् वदति इति अर्थः। शोभनं समीचीनम्। कंपते आत्मनेपदरूपम्। ऊहते आत्मनेपदरूपम्। वर्तते, वर्तते अर्थात् अस्ति इति अर्थः। वर्तते शोभनम् आत्मनेपदरूपम्। स्मयते हसति इति अर्थः। स्मयते आत्मनेपदरूपम्। स्पृशति परस्मैपदम्। तिष्ठति परस्मैपदम्। इच्छति परस्मैपदरूपम्। स्मरति परस्मैपदरूपम्। स्नाति परस्मैपदरूपम्। जायते शोभनं शोभनं। जायते इति आत्मनेपदरूपम्। कामयते, कामयते अर्थात् इच्छां करोति, कामनां करोति। कामयते आत्मनेपदरूपम्। वदति परस्मैपदरूपम्। स्निह्यति परस्मैपदरूपम्। दिशति परस्मैपदरूपम्। लज्जते शोभनं। लज्जते इति आत्मनेपदरूपम्। लज्जां करोति इति अर्थः। पलायते किं रूपम्? शोभनं। पलायते इति आत्मनेपदरूपम्। कर्षति परस्मैपदरूपम्। नयति शोभनं शोभनं। नयति इति अपि परस्मैपदरूपम्। गच्छति परस्मैपदरूपम्। तर्हि मित्राणि, अत्र वयं परस्मैपदीरूपाणि आत्मनेपदीरूपाणि च वयं दृष्टवन्तः। अग्रे यथा वयं पूर्वम् आत्मनेपदी रूपाणि पठितवन्तः, पुनः एकवारम् एतेषाम् अध्ययनं करिष्यामः। अत्र
आत्मनेपदी धातूनां लटलकारे रूपाणि एवं भवन्ति। भवन्तः द्रष्टुं शक्नुवन्ति एध धातु अस्ति। एध अर्थात् वृद्धौ, वर्धते इति अर्थः। तर्हि एध धातोः रूपाणि अनेन प्रकारेण भवन्ति। एधते, एधेते, एधन्ते, एधसे, एधेथे, एधद्वे, एधे, एधावहे, एधामहे। तथैव अपरमेकं रूपं पश्यामः, सह धातु, सहते। तर्हि रूपाणि कथं? सुन्दरं। सहते, सहेते, सहन्ते, सहसे, सहेथे, सहद्वे, सहे, सहावहे, सहामहे। मित्राणि, अत्र वयं वाक्यप्रयोगमपि पश्यामः। तेन अधिका स्पष्टता भविष्यति। यथा युवकः कष्टं सहते, युवकौ कष्टं सहेते, युवकाः कष्टं सहन्ते। त्वं कष्टं सहसे, युवां कष्टं सहेथे, यूयं कष्टं सहद्वे। अहं कष्टं सहे, आवां कष्टं सहावहे, वयं कष्टं सहामहे। अत्र पुस्तके अन्यानि अपि धातुरूपाणि प्रदत्तानि सन्ति। आगच्छन्तु, वयम् अध्ययनं कुर्मः। रिक्तस्थानानि पूरयत। वन्दधातु अस्ति। तर्हि वन्दधातोः रूपाणि कथं भविष्यन्ति? आगच्छन्तु, वयं लिखामः। वन्दते, वन्देते, वन्दन्ते। मध्यमपुरुषे वन्दसे, वन्देथे, वन्दद्वे एवं उत्तमपुरुषे वन्दे, वन्दावहे, वन्दामहे। वयं वदामः खलु वन्दे मातरम्। तर्हि एतद्रूपमस्ति। अहं मातरं वन्दे, आवां मातरं वन्दावहे, वयं मातरं वन्दामहे। अपरमेकं धातुरूपं पश्यामः। कपि, कम्पधातु, कपि, कम्पने, काम्पना इति अर्थः भवति। धातुरूपाणि कम्पते, कम्पेते, कम्पन्ते, कम्पसे, कम्पेथे, कम्पद्वे, कम्पे, कम्पावहे, कम्पामहे। मित्राणि, अत्र भवन्तः वाक्यं स्वयमपि रचयितुं शक्नुवन्ति। वृद्धधातु अस्ति, तस्य रूपाणि अनेन प्रकारेण भविष्यन्ति। वर्धते, वर्धेते, वर्धन्ते, वर्धसे, वर्धेथे, वर्धद्वे, वर्धे, वर्धावहे, वर्धामहे। एतस्य वाक्यप्रयोगं वयं पूर्वं दृष्टवन्तः। तथैव अपरमेकं रूपं पश्यामः। मुदधातु, आनन्दः इति अर्थः। तस्य रूपाणि अनेन प्रकारेण भवन्ति। मोदते, मोदेते, मोदन्ते, मोदसे, मोदेथे, मोदद्वे, मोदे, मोदावहे, मोदामहे।
भवन्तः वाक्यमपि रचयितुं शक्नुवन्ति। तद्यथा बालकः मोदते, बालकौ मोदेते, बालकाः मोदन्ते। अत्र अस्मिन् पुस्तके भवन्तः हलन्तरूपाणि दृष्टवन्तः। भवन्तः वाक्यम् अनेन प्रकारेण अपि वक्तुं शक्नुवन्ति, यथा विद्वान् मोदते, विद्वांसौ मोदेते, विद्वांसः मोदन्ते। त्वं मोदसे, युवां मोदेथे, यूयं मोदद्वे। अहं मोदे, संस्कृतं पठित्वा अहं मोदे। आवां मोदावहे, वयं मोदामहे। तर्हि अनेन प्रकारेण भवन्तः अत्र आत्मनेपदिनः धातूनां रूपाणि द्रष्टुं शक्नुवन्ति। परस्मैपदी पठधातु भवन्तः अत्र द्रष्टुं शक्नुवन्ति, यथा पठति, पठतः, पठन्ति, पठसि, पठथः, पठथ, पठामि, पठावः, पठामः। अत्र परस्मैपदी धातुषु ति, तः, अन्ति, सि, थः, थ, मी, वः, मः इत्येते प्रत्ययाः सन्ति। आत्मनेपदी वन्दधातोः रूपाणि कथं भवन्ति? पश्यन्तु भवन्तः। वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दद्वे, वन्दे, वन्दावहे, वन्दामहे। अत्र भवन्तः स्वयं द्रष्टुं शक्नुवन्ति, आत्मनेपदी धातुषु प्रत्ययाः ते, इते, अन्ते, से, इथे, द्वे, इ, वहे, महे अनेन प्रकारेण भवन्ति। अत्र वयम् अन्यानि रूपाणि पश्यामः। रिक्तस्थानानि पूरयत, परस्मैपदी लिख् धातु। रूपाणि कथं भवन्ति? चलन्तु वयं लिखामः। लिखति, लिखतः, लिखन्ति, लिखसि, लिखथः, लिखथ, लिखामि, लिखावः, लिखामः। इदानीम् आत्मनेपदी स्पर्धधातु अस्ति। तर्हि स्पर्धधातोः रूपाणि कथं? शोभनं। स्पर्धते, स्पर्धेते, स्पर्धन्ते, स्पर्धसे, स्पर्धेथे, स्पर्धद्वे, स्पर्धे, स्पर्धावहे, स्पर्धामहे। मित्राणि, वयं वाक्यप्रयोगमपि कर्तुं शक्नुमः। स्पर्धते अर्थात् किं? स्पर्धां करोति इति अर्थः। बालकः स्पर्धते, बालकौ स्पर्धेते, बालकाः स्पर्धन्ते। त्वं स्पर्धसे, युवां स्पर्धेथे, यूयं स्पर्धद्वे। अहं स्पर्धे, आवां स्पर्धावहे, वयं स्पर्धामहे। अन्यम् एकं रूपं पश्यामः। परस्मैपदी क्रीड धातु अस्ति। प्रथमे पुस्तके वयम् अध्ययनं कृतवन्तः। क्रीडधातोः रूपाणि कथं? सुन्दरं। क्रीडति, क्रीडतः, क्रीडन्ति, क्रीडसि, क्रीडथः, क्रीडथ, क्रीडामि, क्रीडावः, क्रीडामः। आत्मनेपदी धातु
ऊह धातु अस्ति, तस्य रूपाणि कथं भवन्ति? शोभनम्। ऊहते, ऊहेते, ऊहन्ते, ऊहसे, ऊहेथे, ऊहद्वे, ऊहे, ऊहावहे, ऊहामहे। मित्राणि, पाठस्य आधारेण कतिपय प्रश्नाः सन्ति, तेषाम् उत्तराणि वयं पश्यामः। एतेषां प्रश्नानाम् उत्तराणि लिखत। द्रौपदी गङ्गातीरे किं करोति? शोभनम्। द्रौपदी गङ्गातीरे विहरन्ती मोदते। सा किं वीक्षते? समीचीनम्। सा वायुना आनीतम् एकं सुन्दरं पुष्पं वीक्षते। तृतीयः प्रश्नः, भीमसेनः कथं प्रतिष्ठते? सम्यक्। भीमसेनः गदापाणिः सन् प्रतिष्ठते। चतुर्थः प्रश्नः, अग्रे गतः भीमसेनः किम् आलोकते? शोभनम्। अग्रे गतः भीमसेनः कदलीवनम् आलोकते। पञ्चमः प्रश्नः, हनुमान् कथं शेते स्म? सुन्दरम्। हनुमान् स्वर्गद्वारम् आवृत्य शेते स्म। षष्ठः प्रश्नः, कस्य शरीरं स्विद्यते? समीचीनम्। भीमसेनस्य शरीरं स्विद्यते। मित्राणि, इदानीं चतुर्थम् अभ्यासं पश्यामः। पाठे स्थितानि कानिचन वाक्यानि अत्र सन्ति। तेषां प्रश्नवाक्यानि रेखाङ्कितशब्दानाम् आधारेण लिखत। पाण्डवाः बद्रिकाश्रमे रमन्ते। तर्हि प्रश्नः, पाण्डवाः कुत्र रमन्ते? द्वितीयं वाक्यं, द्रौपदी अधिकानि पुष्पाणि कामयते। तर्हि प्रश्नः, शोभनम्। का अधिकानि पुष्पाणि कामयते? तृतीयं वाक्यं, भीमसेनः कदलीवनम् आलोकते। भीमसेनः किम् आलोकते? चतुर्थं वाक्यं, सः गन्धमादनपर्वते मृगयते। तर्हि अत्र प्रश्नः कः भविष्यति? शोभनम्। सः कुत्र मृगयते? पञ्चमं वाक्यं, परमात्मा देहं व्याप्य अवतिष्ठते। कः देहं व्याप्य अवतिष्ठते? षष्ठं वाक्यं पश्यामः। भीमसेनः हनुमन्तं प्रार्थयते। तर्हि एतस्य प्रश्नं, शोभनं। भीमसेनः कं प्रार्थयते? मित्राणि, वयं पञ्चमम् अभ्यासं पश्यामः। एतेषु वाक्येषु परस्मैपदी क्रियापदानि प्रयुक्तानि सन्ति। तत्समानार्थकानि आत्मनेपदी क्रियापदानि कोष्ठके दत्तानि सन्ति। ततः उचितं क्रियापदं चित्वा रिक्तस्थाने लिखत। प्रथमं वाक्यमस्ति, वयं भारतमातरं प्रणमामः। तर्हि अत्र क्रियापदं भविष्यति, वयं भारतमातरं वन्दामहे। वयं यथा पठितवन्तः, वन्दे, वन्दावहे, वन्दामहे। अहं वन्दे, आवां वन्दावहे, वयं वन्दामहे। द्वितीयं वाक्यं पश्यामः। ईश्वरः
भक्तान् कष्टात् रक्षति। ईश्वरः भक्तान् कष्टात् त्रायते। यूयं किं चिन्तयथ? एतस्य समानार्थकं किं भविष्यति? शोभनं। यूयं किं मन्यद्वे? तौ आकाशं पश्यतः। शोभनं। तौ आकाशं वीक्षेते। अग्रे वयं पश्यामः। पञ्चमं वाक्यमस्ति युवां सत्यं वदथः। युवां सत्यं भाषेथे। षष्ठं वाक्यं बालिकाः चित्रं दृष्ट्वा तुष्यन्ति। कुर्वन्तु भवन्तः। अत्र किं भविष्यति? समानार्थकम् आत्मनेपदिनः रूपं शोभनं। बालिकाः चित्रं दृष्ट्वा मोदन्ते। सप्तमं वाक्यम् अहं देवं प्रणमामि। समीचीनम्। अहं देवं वन्दे। वयं विश्वशान्तिम् इच्छामः। इदानीमत्र इच्छामः इति क्रियापदमस्ति, तस्य समानार्थकं शोभनं। वयं विश्वशान्तिं कामयामहे। अहं कामये, आवां कामयावहे, वयं कामयामहे। नवमं वाक्यं पश्यामः। ते मार्गे सन्ति। ते मार्गे वर्तन्ते। क्रमेण यदि रूपं पश्यामः, वर्तते, वर्तेते, वर्तन्ते इति स्पष्टमस्ति। अन्तिमं वाक्यं त्वं कीर्तिं प्राप्नोषि। शोभनं। त्वं कीर्तिं लभसे। अत्र षष्ठः अभ्यासः प्रदत्तः अस्ति। अत्र दत्तं गद्यांशम् उचितेन क्रियापदेन पूरयत। सौकर्याय कानिचित् क्रियापदानि अस्माभिः लिखितानि अपि सन्ति। तद्यथा संस्कृतसाहित्ये अनेकाः कवयित्र्यः वर्तन्ते। तासां जीवनचरित्रविषये वयम् अधिकं न जानीमहे। ज्ञाधातुः अस्ति, तत्र क्रियापदं जानीमहे इति भवति। तासां कृतिः अपि पूर्णतया न लभामहे। प्रायः उपचत्वारिंशानां कवयित्रीणां मुक्तकानि काव्यानि वा अद्य लभामहे। स्वतन्त्रकाव्यकर्तृषु विज्जिका अग्रस्थाने। इदानीमत्र वि प्लस राज धातुः अस्ति, तर्हि रूपं भविष्यति विराजते। स्वतन्त्रकाव्यकर्तृषु विज्जिका अग्रस्थाने विराजते। तस्याः विजयाम्बिका इत्यपि नाम। इदानीमत्र विद् धातुः अस्ति, तर्हि तस्य रूपं विद्यते इति भवति। तस्याः विजयाम्बिका इत्यपि नाम विद्यते। सा कर्णाटके जन्म अलभत। कौमुदीमहोत्सव नामकं नाटकं सा लिखितवती। अपरा कवयित्री तिरुमलाम्बा स्वीयेन वरदाम्बिकापरिणय नामकेन चम्पूग्रन्थेन संस्कृताकाशे शोभते। रघुनाथाभ्युदय नामकस्य ऐतिहासिककाव्यस्य कर्त्री रामभद्राम्बा 17 शतके तञ्जावूरुनगरे अजायत।
पण्डिताः प्रसिद्धकाव्येषु मधुराविजयम् अन्यतमं मन्यन्ते। अस्य कर्त्री गङ्गादेवी विजयनगरस्थापकस्य बुक्करायस्य स्नुषा वर्तते। एवमेव देवकुमारिका, शिलाभट्टारिका, क्षमाराव इत्यादयः अन्याः अपि कवयित्र्यः विद्यन्ते। एतासां कवयित्रीणां काव्यैः संस्कृतसाहित्यलोकः नितरां प्रकाशते। तर्हि मित्राणि, अत्र आत्मनेपदिनः लट्लकारस्य विषयः स्पष्टः स्यात्। सप्तमं स्वाध्यायं वयं पश्यामः। प्रथमं वाक्यम् अवधानेन पठत। द्वितीयवाक्यस्य कर्तृपदं दृष्ट्वा वाक्यानि परिवर्तयत। तद्यथा आकाशे सूर्यः प्रकाशते, आकाशे नक्षत्राणि प्रकाशन्ते। प्रथमे वाक्ये सूर्यः एकवचनमासीत्, अतः प्रकाशते, सूर्यः प्रकाशते। द्वितीये वाक्ये नक्षत्राणि इति बहुवचनप्रयोगः, अतः नक्षत्राणि प्रकाशन्ते। तदनुगुणम् अग्रे क्रमेण वयम् अभ्यासं कुर्मः। प्रथमं वाक्यं सर्वे कीर्तिं कामयन्ते। तस्य उत्तरम् अहं कीर्तिं कामये। अत्र अहम् उत्तमपुरुष एकवचनम्, अतः अहं कीर्तिं कामये इति उत्तरम् अस्ति। द्वितीयं वाक्यं पश्यामः। यूयं नितरां मोदद्वे। तौ नितरां मोदेते। तृतीयं वाक्यं युवकौ गुरुं वन्देते। वयं गुरुं वन्दामहे। चतुर्थम् एताः संस्कृतेन भाषन्ते। यूयं संस्कृतेन भाषद्वे। पञ्चमं वाक्यं भवान् न स्पर्धते, भवन्तौ न स्पर्धेते। षष्ठं वाक्यं के कष्टात् पलायन्ते, कौ कष्टात् पलायेते। अत्र कौ इति द्विवचनस्य रूपम्, अतः पलायेते, पलायते, पलायेते, पलायन्ते इति क्रमेण एकवचनं, द्विवचनं, बहुवचनं च भवति। वयं संस्कृतोन्नतिम् अपेक्षामहे, आवां संस्कृतोन्नतिम् अपेक्षावहे। तौ किमर्थं शङ्केते, यूयं किमर्थं शङ्कद्वे। तौ किमर्थं शङ्केते, यूयं किमर्थं शङ्कद्वे। भवत्यः किम् ऊहन्ते, त्वं किम् ऊहसे। एतौ कष्टं सहेते, वयं कष्टं सहामहे। अहं क्रीडाम् आलोके, युवां क्रीडाम् आलोकेथे। खद्योतः द्योतते, खद्योताः द्योतन्ते। अत्र खद्योताः इति बहुवचनस्य रूपम्, अतः द्योतन्ते इति क्रियापदमपि बहुवचनस्य भवति। खद्योतः द्योतते, खद्योताः द्योतन्ते। अत्र खद्योताः इति बहुवचनस्य रूपम्, अतः क्रियापदम् अपि बहुवचनं भवति। त्वम् आसन्दे विराजसे, ते आसन्दे विराजन्ते। आवां वर्धावहे,
भवन्तः वर्धन्ते, ताः सत्कार्ये रमन्ते, वयं सत्कार्ये रमामहे। पुष्पाणि वृक्षे शोभन्ते, पुष्पं वृक्षे शोभते। युवां विजयं लभेथे, अहं विजयं लभे। वयं राष्ट्राय प्रयतामहे, सर्वे राष्ट्राय प्रयतन्ते। तर्हि अस्मिन् पाठे वयं लट्लकारस्य आत्मनेपदिनः अध्ययनं कृतवन्तः। अत्र सूक्तिः अपि प्रसिद्धा अस्ति, सत्यमेव जयते नानृतम्, अर्थात् सत्यस्य एव विजयः भवति, न अनृतम्, असत्यस्य विजयः न भवति इति सरलः अर्थः। तर्हि भवन्तः पुनः पुनः एतस्य पाठस्य अध्ययनं कुर्वन्तु। नमो नमः, धन्यवादः।